एकम चित्रम सहस्त्र अक्षराणाम समतुल्य भवति एतस्य कृते संस्कृतस्य महत्ताम दर्शयितुम् इदानीं प्रस्तुतम अस्ति अस्माकम् इतो अपि एकः कार्यक्रम चित्रकला। चित्रकला कार्यक्रमस्य संचालनाय अहम् कर्णावतीतः कुसुम भगिनीं निवेदयामि यत् सा आगत्य चित्रकला माध्यमेन संस्कृतस्य महत्ताम प्रदर्शयेत्। कुसुम भगिनी नमो नमः भगिनी। नमो नमः। नमो नमः। अच्छा बस एक मिनट। हाँ हे बुद्ध, हे परमात्मा, यदि भारः अधिकं भवति तर्हि किं करोमि? अहो मनुष्य, शरीरस्य भारस्य कृते प्रतिदिनं व्यायामं करोतु। जीवनस्य भारस्य कृते श्वासानां गति उपरि ध्यानं करोतु। धनस्य भारस्य कृते दानं करोतु। मस्तिष्के यदि अहंकारस्य भारम् अस्ति तर्हि कृतज्ञता प्रदर्शयतु। तथा च हृदयस्य भारस्य कृते क्षमाम् अनुसरतु। यत् पृथिव्याः गुरुत्वकर्षणस्य दिशि चलित्वा सा वयं सहाय करोति, तत् प्रकृतिचक्राय सामञ्जस्य यदि कार्यं कर्तु तर्हि आनन्दं भविष्यति। यतः संस्कृत भारत्याः छात्राः भवत्या पुरतः पौराणिक दिनचर्या आवश्यकी या विषय उपरि चित्रकला प्रदर्शयति। नमो नमः। मम नाम आरवी अस्ति। अहं सूर्य ऊर्जायाः विषये वदिष्यामि। सूर्य ही एव प्रकृत्याः समय चक्र दर्शितवति। दिनाः रात्रि शीत उष्ण ऋतु च एतानि सर्वाणि सविदुः गत्या एव वर्तते। मनुष्य अपि यदि स्वदिनचर्या दिवकरस्य योजने कुर्वन्ति तर्हि आत्मसंतुलेन जीवनं तथा च दिनम अधिकतम सार्थकम कर्तुम शक्नवन्तः। धन्यवाद। नमः। मम नाम अपराजिता अस्ति। अहं रांची नगरे वसामि। अहं चित्र दूरवाणी च मध्ये चित्रकला प्रस्तुत करोमि। मम विषयः योगः अस्ति। योगः शरीर मनः अभ्यास अस्ति। योगस्य विभिन्नानि मुद्राणि, श्वास तकनीकी, ध्यानम् एतत् सर्वे योगस्य भाग सन्ति। ईशः एक अभ्यास अस्ति या भारतात् एव आरम्भ जाता। भौतिक योग अस्माकं शरीरस्य शक्ति संतुलनं नमयत इत्यादीनां वर्धनं करोति। योगः विविध प्रकाराणां भवति, यथा भुजंगासनं, बलासनं, हलासनं इत्यादीनि। मानसिक योग अस्माकं मानसिक तनावं न्यूनं करोति। पठनं, ध्यानं मनसि कृते उत्तम योग अस्ति। योगः विविध प्रकारे भवति। सूर्यनमस्कार सैल्यूटेशन इति कथ्यते, अस्माकं शरीरस्य कटि तथा च मांसपेशीं सुदृढं करोति। प्राणायामः योगी क्रिया अस्ति, यस्यां श्वासस्य उपरि ध्यानं केन्द्रितं भवति। प्राणायामः अपि विविध प्रकारे भवति, यथा भस्त्रिका प्राणायामः, नाडीशोधन प्राणायामः इत्यादि। पठनम् अस्माकं मनस्य सर्वोत्तम व्यायामः अस्ति। एतत् अस्माकं स्मरणशक्ति वर्धयति। कोऽपि किमपि पठितुं शक्नुवन्ति। ध्यानं योगस्य भागः अस्ति, यत् अस्माकं मनस्य शान्ति एकाग्रतयोः कृते लाभप्रदं भवति। ये जनाः योगं कुर्वन्ति ते तनावरहिता, स्वास्थ्य सकारात्मकः भवन्ति। ते सम्यक् निद्रामपि प्राप्नुवन्ति। योगः अस्माकं दैनिकजीवने आवश्यकः अस्ति, यत् अयम् आत्मनस्य मनस्य शरीरस्य च नियन्त्रणाय सहायं करोति। इदं तत् महत्त्वं यत् अस्माकं प्रतिदिनं भोजनं
व्यायामात् लभ्यते स्वास्थ्य दीर्घायुषं बलम सुखम आरोग्यं परमं भाग्यं स्वास्थ्यं सर्वथ साधनम्। नमो नमः, मम नाम आचिका बनर्जी अस्ति। दानम् एव संसारस्य जीवानां कृते उदारभावं मैत्रीभावं च उत्पादयति। मम समीपे यावत् अपि अस्ति तस्य यदि किञ्चित् अंशभागेन अपि अन्येषां जनानां मूलभूत आवश्यकता पूर्ण भवति तर्हि मम दिनं सफलं भवति। हरि ओम्। नमो नमः महोदया भगिनीया वासुदेवसुतं देवं कंसचाणुर्मर्दनं देवकी परमानंदन कृष्णं वंदे जगद्गुरुं कृष्णं वंदे जगद्गुरुं। मम नाम शीतलराव, अहं बेंगलुरुनगरे वसामि। भवन्तः इदानीं मम हस्तकलायाः चित्राणि पश्यन्ति। अत्र दैनिकदिनचर्या उपयुक्तानि किञ्चित् रेखाचित्राणि सन्ति, तत्र सम्यक् पश्यन्तु। एतस्य कृते अहं सर्वेषां कृतज्ञता ज्ञापनं करोमि। धन्यवादः। नमो नमः, अहं कोमल नागराज अस्मि। अहं मुंबई नगरे वसामि। क्षमा अस्माकं दिनचर्यायां एका आवश्यकी क्रिया अस्ति। क्षमा वीरस्य भूषणम्। सर्वेषां क्षमां याचति, सर्वेषां क्षमयति च अपि मनसा शुद्धिं भवति। तदनन्तरं शयनम् अपि प्रशान्तात्मन् अभिजाच्य भवति। धन्यवादः। हरि ओम्। सर्वेषाम् अन्तर्मने विराजितम् ईश्वरं नमामि। अहम् आचार्य साक्षी कसाना अस्मि। अहम् दिल्ली नगरे वसामि। मंत्र ऊर्जा संपूर्ण ब्रह्मांड ओम इतस्य तरंगात्मक ऊर्जा व्याप्त अस्ति। मंत्रः मनुष्यं परमात्मा प्राप्तुं मार्गः प्रशस्त करोति। कथ्यते अपि मन्यते गायते आत्मा दीयेनः, अर्थात येन परमा आत्मानः तथा च परमात्मानः ज्ञानं भवेत् स एव मंत्रः। अतएव सब दिनचर्यायां नियमित रूपेण एकस्य कोऽपि मंत्रस्य साधनाम अवश्यमेव कुर्वन्तु। मंत्र सिद्ध अस्मान् अध्यात्म च सकारात्मक ऊर्जां ददाति। सर्वेषां धन्यवादः। हरि ओम्।